अथ समाधिपादः अथ योगानुशासनम् योगः चित्तवृत्तिनिरोधः तदा द्रष्टुः स्वरूपे अवस्थानम् वृत्तिसारूप्यम् इतरत्र वृत्तयः पञ्चतैयः क्लिष्टाक्लिष्टाः प्रमाण विपर्यय विकल्प निद्रा स्मृतयः प्रत्यक्ष अनुमान आगमाः प्रमाणानि विपर्ययो मिथ्याज्ञानम् अतद्रूपप्रतिष्ठम् शब्दज्ञानानुपाति वस्तुशून्यो विकल्पः अभावप्रत्ययालम्बना तमो वृत्तिर्निद्रा अनुभूतविषय असम्प्रमोषः स्मृतिः अभ्यासवैराग्याभ्याम् तन्निरोधः तत्र स्थितौ यत्नोऽभ्यासः स तु दीर्घकालनैरन्तर्य सत्कार आदरा आसेवितो दृढभूमिः दृष्टानुश्रविकविषयवितृष्णस्य वशीकारसंज्ञा वैराग्यम् तत्परम् पुरुषख्यातेः गुणवैतृष्ण्यम् वितर्क विचार आनन्द अस्मितारूप अनुगमात् सम्प्रज्ञातः विरामप्रत्यय अभ्यासपूर्वः संस्कारशेषः अन्यः भवप्रत्ययो विदेहप्रकृतिलयानाम् श्रद्धा वीर्य स्मृति समाधिप्रज्ञा पूर्वक इतरेषाम् तीव्रसंवेगानाम् आसन्नः मृदु मध्य अधिमात्रत्वात् ततोऽपि विशेषः ईश्वर प्रणिधानाद्वा क्लेश कर्म विपाक आशयैः अपरामृष्टः पुरुषविशेष ईश्वरः तत्र निरतिशयं सर्वज्ञबीजम् स एष पूर्वेषामपि गुरुः कालेनानवच्छेदात् तस्य वाचकः प्रणवः
तज्जपः तदर्थभावनम् ततः प्रत्यक्चेतनाधिगमः अपि अन्तरायाभावश्च व्याधिस्त्यान संशय प्रमाद आलस्य अविरति भ्रांतिदर्शन अलब्ध भूमिकत्व अनवस्थितत्वानि चित्त विक्षेपाः ते अन्तरायाः दुःख दौर्मनस्य अङ्गमे जयत्व श्वासप्रश्वासाः विक्षेपसह भुवः तत्प्रतिषेधार्थम् एकतत्त्वाभ्यासः मैत्री करुणा मुदितोपेक्षाणां सुखदुःख पुण्यापुण्यविषयाणां भावनातः चित्तप्रसादनम् प्रच्छर्दन विधारणाभ्याम् वा प्राणस्य विषयवती वा प्रवृत्तिरुत्पन्ना मनसः स्थितिनिबन्धिनी विशोका वा ज्योतिष्मति वीतरागविषयं वा चित्तम् स्वप्ननिद्रा ज्ञानालम्बनं वा यथाभिमत ध्यानाद्वा परमाणु परममहत्वान्तः अस्य वशीकारः क्षीणवृत्तेः अभिजातस्येव मणेः ग्रहीतृ ग्रहण ग्राह्येषु तत्स्थ तदञ्जनता समापत्तिः तत्र शब्दार्थज्ञानविकल्पैः सङ्कीर्णा सवितर्का समापत्तिः स्मृतिपरिशुद्धौ स्वरूपशून्येव अर्थमात्रनिर्भासा निर्वितर्का एतयैव सविचारा निर्विचारा च सूक्ष्मविषया व्याख्याता सूक्ष्मविषयत्वञ्च अलिङ्गपर्यवसानम् ता एव सबीजसमाधिः निर्विचारवैशारद्ये अध्यात्मप्रसादः ऋतम्भरा तत्र प्रज्ञा श्रुतानुमा